नमस्ते। आइए हम मिलकर संध्या करते हैं और सीख लेते हैं कि जो हमारा नित्य कर्म है, जो प्राचीन भारतीय परंपरा का नित्य कर्म है, वो संध्या जो आज भी हम जिसका स्नेह अपने साथ तोड़ नहीं पाए हैं, आज भी आरतियों के रूप में हम संध्या करते हैं, वही संध्या हमारे प्राचीन पूर्वज संस्कृत आदि भाषाओं में कैसे करते थे। वैसे हिंदू मत में बहुत सारे अलग अलग शाखाएं प्रशाखाएं हैं और उनमें संध्या का थोड़ा थोड़ा सा भेद है, लेकिन उस भेद के साथ जो संध्या इस समय प्रस्तुत है, आइए संध्या को सीखने का काम करते हैं। संध्या मुश्किल से 7 मिनट की होती है। यदि इसमें बीच में आने वाले प्राणायाम को भी किया जाए तो ये 9 मिनट की हो जाती है। इससे ज़्यादा समय इसमें लगता नहीं है, लेकिन आश्चर्य ये है कि हम 9 मिनट की संध्या के लिए भी समय नहीं निकाल पाते हैं। संध्या में जो जो क्रियाएं बीच में आएंगी, संध्या में जो जो मंत्र बीच में आएंगे उनका उच्चारण, और जो क्रियाएं बीच में आएंगी वो क्रियाएं आपको सीख लेना ज़रूरी है। संध्या शुरू होती है गायत्री मंत्र से, आप अच्छे से जानते हैं। तो मैं आपसे भी निवेदन करूंगा कि मेरे साथ भी संध्या करने का प्रयास कीजिए। आप जहां हैं वहीं पालथी मारकर कहीं बैठ जाइए और आइए संध्या करते हैं। प्रयास कीजिए मेरे साथ जुड़ने का। जो मंत्र जानते हैं उन मंत्रों को मेरे साथ बोलिए, जो मंत्र नहीं जानते उन्हें शांति से सुनकर समझने का प्रयास कीजिए। कालांतर में बार बार सुन लेने से आपको ये मंत्र अच्छे से याद हो जाएंगे। अथ संध्या। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ये शिखाबंधन मंत्र है। जिनकी शिखाएं हों वो इस मंत्र के तुरंत बाद अपनी शिखाओं में गांठ लगा लें। ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः। इस मंत्र के साथ हम 3 आचमन करते हैं। उतना जल हाथ में लेते हैं जितना जल हमारे कंठ तक होकर हृदय तक पहुंच जाए और कफ निवृत्ति हो जाए। 3 आचमन करते हैं बिना किसी जप के, बिना किसी मंत्र के। हाथ धो लेते हैं। अब बाएं हाथ में जल ले लेते हैं। दाएं हाथ की मध्यमा और अनामिका, इन 2 उंगलियों से हम अंग स्पर्श करेंगे। पहले दाईं ओर के अंगों पर, फिर बाईं ओर के अंगों पर। ओम वाक् वाक्, ओम प्राणः प्राणः, ओम चक्षुः चक्षुः, ओम श्रोत्रं श्रोत्रं, ओम नाभिः, ओम हृदयं, ओम कंठः, ओम शिरः, ओम बाहुभ्यां यशोबलम्, ओम करतल करपृष्ठे। एक बार फिर से जल ले लेंगे दाहिने हाथ में, और इस बार हम मार्जन करेंगे। बाएं हाथ में जल ले लेंगे, माफ़ कीजिए, बाएं हाथ में जल ले लेंगे और इस बार हम छींटे देंगे। ओम भूः पुनातु शिरसि, ओम भुवः पुनातु नेत्रयोः, ओम स्वः पुनातु कंठे, ओम महः पुनातु हृदये, ओम जनः पुनातु नाभ्याम्, ओम तपः पुनातु पादयोः, ॐ सत्यं पुनातु पुनः शिरसि। ॐ खं ब्रह्म पुनातु सर्वत्र। इसके बाद हम मंत्र सहित प्राणायाम करते हैं और मंत्र सहित प्राणायाम में हम श्वास को बाहर रोकते हैं, भीतर रोकते हैं और उसके साथ मंत्र पाठ करते हैं। तो मैं, ताकि आप यहाँ समझ सकें, मेरे ब्रह्मचारी उस प्राणायाम को करेंगे और मैं केवल निर्देश दूंगा। मैं क्योंकि बोलने के साथ नहीं कर पाऊंगा। इसमें जो मंत्र पाठ होता है वो मन में होता है। समंत्रक प्राणायामः। श्वास को धीरे धीरे बाहर निकाल दीजिए और बाहर रोक लीजिए। ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम। ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम। भीतर भर लीजिए श्वास को और भीतर रोक लीजिए। ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम। फिर से श्वास को बाहर निकाल दीजिए और बाहर रोक लीजिए। ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम। भीतर भर लीजिए श्वास को, भीतर रोक लीजिए। ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम। पुनः बाहर निकाल दीजिए श्वास को, बाहर रोक लीजिए और मन में जप कीजिए। ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम। फिर भीतर भर लीजिए श्वास को, रोक लीजिए भीतर। ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम। सामान्य श्वास प्रश्वास कर लीजिए। ओम ऋतंच सत्यंचाभिधातपसोऽध्यजायत ततो रात्रजायत ततः समुद्रोऽर्णवः समुद्रादर्णवादधि संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशी। सूर्याचन्द्रमसौ धाता यथा पूर्वमकल्पयत् दिवं च पृथिवीं चान्तरिक्षमथो स्वः। ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः। यदि कंठ में कफ हो तो इस मंत्र के बाद पुनः आचमन करेंगे। आचमन। ॐ प्राचीदिगग्निरधिपतिरसितो रक्षितादित्यायिषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम ईशुभ्यो नम एभ्यो वस्तु। योऽस्मान् द्वेष्टि यं वयं द्विष्मस्तं वोजम्भे दद्मः। दक्षिणादिगिन्द्रोऽधिपतिस्थिरश्चिराजी रक्षिता पितर ईशवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम ईशुभ्यो नम एभ्यो अस्तु। योऽस्मान् द्वेष्टि यं वयं द्विष्मस्तं वोजम्भे दद्मः। प्रतीचिदिग्वरुणोऽधिपतिः प्रीदाकूरक्षितान्नमिषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम ईशुभ्यो नम एभ्यो वस्तु। योऽस्मान् द्वेष्टि यं वयं द्विष्मस्तं वो जम्भे दद्मः। उदीची दिक्सोमोऽधिपतिः स्वजो रक्षिता शनिरिषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम ईशुभ्यो नम एभ्यो वस्तु। योऽस्मान् द्वेष्टि यं वयं द्विष्मस्तं वो जम्भे दद्मः। ध्रुवादिग्विष्णुरधिपतिः कल्माषग्रीवो रक्षिता वीरुधैषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम ईशुभ्यो नम एभ्यो वस्तु। योऽस्मान् द्वेष्टि यं वयं द्विष्मस्तं वो जम्भे दद्मः। ऊर्ध्वादिग्बृहस्पतिरधिपतिः श्वित्रो रक्षिता वर्षमीशवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम ईशुभ्यो नम एभ्यो वस्तु। योऽस्मान् द्वेष्टि यं वयं द्विष्मस्तं वो जम्भे दद्मः। ॐ उद्वयन्तमसस्परिस्वः पश्यन्त उत्तरं देवं देवत्रा सूर्यमगन्म ज्योतिरुत्तमम् उदुत्यञ्जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं चित्रं देवानामुद्गादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्तुषश्च स्वाहा। तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात्। हाथ जोड़ लेंगे। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। हे ईश्वर दयानिधे, भवत्कृपयानेन जपोपासनादिकर्मणा धर्मार्थकाममोक्षाणां सद्यः सिद्धिर्भवेन्नः। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ शांति शांति शांति। यह हमारा पहला यज्ञ, जिसे ब्रह्म यज्ञ अथवा संध्या के नाम से जाना जाता है। इसके अनंतर जो दूसरा इसी क्रम में यज्ञ होता है वो देव यज्ञ अर्थात अग्निहोत्र। उसका एक वीडियो, उसका डिस्क्रिप्शन में आपको लिंक मिल जाएगा, उसे भी ज़रूर देखें और ज़रूर सीखें। ये बस मुश्किल से 8-10 मिनट की दोनों क्रियाएं होती हैं, दोनों समय करनी चाहिए। नमस्ते।